श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्यदर्पणस्य पाठम् अनुवर्तयामि। पूर्वस्मिन् पाठे अस्माभिः विश्वनाथोक्तकाव्यलक्षणस्य विचारः दृष्टः। काव्यलक्षणनिरूपणानन्तरं विश्वनाथः काव्यदोषाणां विषये वक्ति। काव्यदोषाणां विषये विचारकरणात् प्राक् दोषाः कीदृशाः इति अस्माभिः ज्ञेयं भवति। अस्मिन् लोके सर्वोऽपि जनः गुणेभ्यः स्पृहयति, दोषेभ्यश्च दूर एव तिष्ठति इति तु सर्वे वयं जानीमः। उत्तररामचरिते भवभूतिः वदति यत् गुणाः पूजास्थानम् इति। तेनैव गुणविरोधिनां दोषाणां निन्द्यत्वं स्वयमेव ज्ञायते। अत एव ये सद्गुणैः भूषिताः सज्जनाः भवन्ति तेषु सर्वेषामपि प्रीतिः स्वाभाविकतया जायते। किन्तु ते गुणाः यदि दोषैः स्पृष्टाः युक्ताः वा भवन्ति तदा तेऽपि दोषाः इव दूरीकर्तव्याः एव भवन्ति। कुतः इति चेत् तत्र गुणानामपेक्षया दोषाः एव प्रबलाः दृश्यन्ते, दोषाणामेव प्रभावः अधिकः दृश्यते। अत एव एकं सुभाषितं वदति, दुर्जनः परिहर्तव्यः विद्यया भूषितोऽपि सन् मणिना अलङ्कृतः सर्पः किमसौ न भयङ्करः इति। मणिना अलङ्कृतोऽपि सर्पः यथा भयङ्करः भवति तथैव विद्यया भूषितोऽपि दुर्जनः परिहर्तव्यः भवति। कुतः दुर्जने विद्या अस्ति चेदपि तदपेक्षया तस्मिन् वर्तमानाः दोषाः एव प्रबलाः भवन्ति। मणिना अलङ्कृतः सर्पः भयङ्करः भवति तत्र वर्तमानेन विषयेण। एवं रीत्या लोके यथा भवति काव्येपि एष विचारः अर्थात् दोषविचारः यथावत् स्वीकृतः दृश्यते। यतः काव्यं लोकस्यैव प्रतिबिम्बभूतं खलु। लोकात् सम्पूर्णतया भिन्नं तु न भवति काव्यं। काव्यात्मनः रसस्य अभिव्यञ्जकाः माधुर्यादयः गुणाः कविभिः सहृदयैश्च समाद्रियन्ते। किन्तु रसापकर्षलक्षणाः दोषाः सर्वैरपि हेयत्वेन परिगण्यन्ते। काव्यप्रयोजनमौलिभूतः रसास्वादसमुद्भूतः विगलितवेद्यान्तरानन्दः न लभ्यते काव्येभ्यः तत्रस्थानां दोषाणां कारणात्। अतः दोषैः काव्यस्य परमप्रयोजनमेव विहन्यते इत्येतत्तु निश्चितम्। इदानीं कविराजविश्वनाथेन काव्यलक्षणं किमिति दत्तं। वाक्यं रसात्मकं काव्यम् इति उक्तं तेन। रस एव काव्यस्य आत्मा इत्यनेन किं ज्ञायते? रसस्य प्रतिपादने रसस्य आस्वादने च यः कोऽपि दोषः न भवेत्। इदानीं वयं लोके अनुभवामः
भोजनं कुर्वन्तः स्मः इति चिन्तयन्तु। तत्र भोजनम् अत्यन्तं षड्रसोपेतमस्ति, अत्यन्तं रुचिकरमस्ति, किन्तु मध्ये मध्ये लघु लघु अश्मखण्डाः तण्डुलवत् दृश्यन्ते। तान् यदि मुखे स्थापयामः तर्हि अवश्यमेव भोजनरसास्वादे ते विघ्नम् उत्पादयन्ति, तत्र सन्देहः एव नास्ति। तथैव काव्येपि वयं जानीमः, रसः आत्मस्थाने भवति, पुनः अन्यानि अपि कानिचन तत्त्वानि भवन्ति, वक्रोक्तिः इति भवति, अलङ्काराः भवन्ति, औचित्यं भवति, गुणाः भवन्ति, एवम् अनेकानि तत्त्वानि भवन्ति। किन्तु काव्यस्य परमप्रयोजनं निर्वर्त्यते रसेनैव। तथा रसेन निर्वर्तनीयं काव्यस्य परमप्रयोजनम् इति चेत् रसस्य कृते कोऽपि बाधः न भवेत्। यतः अस्माकं जीवनेपि अस्माकं देहे इति चिन्तयन्तु, आत्मानमुद्दिश्यैव सर्वं भवति। तथैव काव्येपि रसः काव्यस्य आत्मा, तं रसमुद्दिश्यैव अन्यानि तत्त्वं लभन्ते। तत्त्वमित्युक्ते अलङ्कारत्वं, गुणत्वं, दोषत्वम् एवमित्यादि। रसस्य किञ्चित् विघातः भवति चेदपि, किञ्चिदिव भवति चेदपि विघातः, काव्यसौन्दर्यम् अवश्यं नश्यति। रसधर्मत्वेन गुणाः गुणत्वं प्राप्नुवन्ति, रसपोषकत्वद्वारा अलङ्काराः अलङ्कारत्वं प्राप्नुवन्ति। तथैव दोषाः दोषत्वं प्राप्नुवन्ति रसविघातकत्वद्वारा, अन्यथा तेषां दोषत्वमेव न सङ्गच्छति। अतः रसविघातकत्वं, रसापकर्षकत्वम् इत्येतत् दोषस्य सामान्यं लक्षणं। तेषां दोषाणां, बहूनां दोषाणाम् इत्युक्ते दोषः पञ्चधा विभक्तः, तं विषयं वयम् अग्रे पश्यामः। शब्द पददोषाः, अर्थदोषाः इत्यादि। तत्र दोषाणां विशेषलक्षणानि उक्तानि। व्याकरण विरुद्धं भवति च्युतसंस्कृति दोषः एवमित्यादि। किन्तु दोषाणां विशेषलक्षणं किमपि भवतु नाम, यदि तस्य रसापकर्षकत्वरूप सामान्यं लक्षणं न अन्वेति, तदा तस्य दोषत्वमपि न सम्भवति इत्येव वक्तव्यं भवति। एवं वाक्यं रसात्मकं काव्यम् इति यदुक्तं विश्वनाथेन, तस्य लक्षणस्य स्पष्टता प्रतिपादनार्थं दोषाणामपि प्रस्तुतिं करोति विश्वनाथः। दोषाः पुनः काव्ये किं स्वरूपाः इत्युच्यन्ते। साहित्यदर्पणस्य मूलपङ्क्तिः इयं। किं स्वरूपाः दोषाः काव्ये। वाक्यं रसात्मकं काव्यम् इत्येतत् कारिकायाः प्रथमार्धः भवति इत्येषा। तस्य उत्तरार्धः भवति दोषास्तस्यापकर्षकाः इति। वाक्यं रसात्मकं काव्यं दोषास्तस्यापकर्षकाः, तेन तस्य इति शब्दः साक्षादेव रसं प्रति गच्छति। श्रुतिदुष्ट अपुष्टार्थत्वादयः काणत्वखञ्जत्वादयः इव काव्ये
दोषाः कथं कार्यं कुर्वन्ति इत्येतत् एवं विवृणोति। श्रुतिदुष्ट अपुष्टार्थ। श्रुतिदुष्ट इत्येषः शब्ददोषः, पददोषः। अपुष्टार्थः अर्थदोषः। शब्दार्थौ कीदृशौ काव्यस्य शरीरम् इति अस्माभिः ज्ञातमेव पूर्वं। तेन शरीरे वर्तमानाः दोषाः इव एते पददोषाः अर्थदोषाश्च। तेन श्रुतिदुष्ट अपुष्टार्थत्वादयः दोषाः काणत्वखञ्जत्वादयः इव। काणत्वं खञ्जत्वञ्च शरीरे एव सम्भवति, न तु आत्मनि। काणत्वं नाम एकमेव एकाक्षीविकारः। एकाक्षीविकारः इत्युक्ते एकया एव एकमेव अक्षी दर्शनकर्मणि समर्थं भवति। द्वयमपि न इत्यर्थे काणः इति उच्यते। यस्य एकमेव अक्षी कार्यं करोति तस्य। खञ्जत्वं नाम एकचरणविकारः। एक एव चरणः पङ्गुः इति उच्यते खञ्जत्वम्। एतद् द्वयमपि शरीरे यथा सम्भवति तथैव पददोषाः अर्थदोषाश्च काव्यस्य शरीर एव सम्भवन्ति। यतोहि शब्दार्थौ काव्यस्य शरीरं भवति। अग्रे शब्दार्थद्वारेण देहद्वारेण इव व्यभिचारिभावादेः स्वशब्दवाच्यत्वादयः मूर्खत्वादयः इव साक्षात् काव्यस्य आत्मभूतं रसम् अपकर्षयन्तः काव्यस्य अपकर्षकाः इत्युच्यन्ते। किन्तु आत्मनि वर्तमानः विकारः अपि आत्मनि वर्तमानः दोषः अपि शरीरद्वारा एव अभिव्यज्यते। तेन शब्दार्थद्वारेण आत्मरूपस्य रसस्य ये दोषाः भवन्ति, नाम काव्ये ये दोषाः भवन्ति ते शब्दार्थद्वारा एव अभिव्यज्यन्ते। इदानीं स्वशब्दवाच्यत्वम् इति कश्चन दोषः अस्ति। तद्विषये अत्र विश्वनाथः किञ्चित् उक्तवान्। कथमिति चेत् स्वशब्दवाच्यत्वं रसः, स्थायीभावः, व्यभिचारिभावाः इत्यादयः यदि स्वशब्देन उच्यन्ते तर्हि अयं दोषः सम्भवति। रसस्य स्वशब्दवाच्यत्वं कथं सम्भवति? रसशब्देन वा शृङ्गारादिशब्देन वा यदि प्रयुज्यते तदा रसस्य स्वशब्दवाच्यत्वं सम्भवति। तत्र उत्तररामचरिते एकं वाक्यमस्ति, पुटपाकप्रतीकाशो रामस्य करुणोरसः इति। तत्र करुणः इत्यपि शब्दः प्रयुक्तः, रसः इत्यपि शब्दः प्रयुक्तः। वीरो रसः किमयमेत्युत दर्प एव इति कुशस्य विचारे तत्रैव तस्मिन्नेव नाटके वर्तते। तत्रापि वीरो रसः इति वीरशब्दोऽपि प्रयुक्तः, रसशब्दोऽपि प्रयुक्तः। एवं रीत्या रसस्य स्वशब्दवाच्यत्वं सम्भवति। एवमेव लज्जा इत्यादि शब्दाः यदि प्रयुज्यन्ते तदा व्यभिचारिणामपि स्वशब्दवाच्यत्वं सम्भवति। एवं व्यभिचारिभावादेः स्वशब्दवाच्यत्वादयः दोषाः कीदृशाः भवन्ति? मूर्खत्वादयः एव। मूर्खत्वं कथं भवति? मूर्खत्वं तु अस्माकं देहस्य शरीरस्य दोषः न, परन्तु आत्मनः एव अस्माकं व्यक्तित्वस्यैव दोषः भवति मूर्खत्वम् इत्येतत्। अतः काव्येऽपि स्वशब्दवाच्यत्वादयः दोषाः कीदृशाः भवन्ति? साक्षादेव आत्मनः दोषाः भवन्ति। अतः काव्यस्य आत्मभूतं रसम् अपकर्षयन्तः काव्यस्य अपकर्षकाः इत्युच्यन्ते ते दोषाः। येषां विशेषोदाहरणानि वक्ष्यामः इति वदति, नाम अग्रे वक्ष्यति। सप्तमे परिच्छेदे यत्र दोषाणां निरूपणं कृतमस्ति विश्वनाथेन तत्र
एवं दोषाणां स्वरूपं निरूप्य गुणादयः किं स्वरूपाः इति वक्ष्यति। गुणादयः किं स्वरूपाः इत्युच्यन्ते इति मया तदा एव उक्तं। रसाभिव्यञ्जकत्वेनैव गुणानां गुणत्वं सम्भवति, यथा रसापकर्षकत्वेन दोषाणां दोषत्वं सम्भवति तथा। अत एव गुणानां विषये एवं वक्ति। उत्कर्षहेतवः प्रोक्ताः गुणालङ्काररीतयः। गुणाः अलङ्काराः रीतयश्च उत्कर्षहेतवः इति प्रोक्ताः। समग्रकारिका इदानीं किं सञ्जाता? वाक्यं रसात्मकं काव्यं दोषास्तस्यापकर्षकाः उत्कर्षहेतवः प्रोक्ताः गुणालङ्काररीतयः। अत्र सम्यग् रूपेण एतस्य प्रतिपादनं करोति विश्वनाथः। गुणाः शौर्यादिवत्, अलङ्काराः कटककुण्डलादिवत्, रीतयः अवयवसंस्थानविशेषवत्। देहद्वारेणैव शब्दार्थद्वारेण तस्यैव काव्यस्य आत्मभूतं रसम् उत्कर्षयन्तः काव्यस्य उत्कर्षकाः इत्युच्यन्ते इत्युक्तम्। एकैकशः पश्यामः इदानीं। गुणाः शौर्यादिवत् इत्युक्तम्। शौर्यं कस्य धर्मः भवति? शरीरधर्मो वा आत्मधर्मो वा? आत्मधर्मः एव भवति। एवं शौर्यादयः यथा आत्मधर्माः भवन्ति तथैव माधुर्यादयः गुणाः काव्यात्मनः रसस्य धर्माः भवन्ति। साक्षात् धर्माः, गुणैः विना रसः नाभिव्यज्यते, अतः रसधर्माः भवन्ति गुणाः। माधुर्यादयः गुणाः इत्युक्ते माधुर्य, ओजस्, प्रसादश्च, एते त्रयः एव गुणाः बहुभिः आलङ्कारिकैः अङ्गीकृताः सन्ति। वामनादयः दशगुणान् अङ्गीकुर्वन्ति, दशशब्दगुणाः, दश अर्थगुणाः इति। परन्तु माधुर्यम्, ओजः, प्रसादश्चेति त्रयः गुणाः शब्दार्थभेदेन अङ्गीकृताः मम्मटादिभिः। विश्वनाथः अपि तदेव अङ्गीकरोति। माधुर्यादयः गुणाः शौर्यं, क्रौर्यं, सज्जनता, दुर्जनता इत्यादीनि सर्वाणि अपि आत्मनः एव धर्माणि भवन्ति, आत्मनः एव धर्माः भवन्ति, न तु शरीरस्य धर्माः। तथैव अलङ्काराः नाम कटककुण्डलादिवत्। अलङ्काराः के? शब्दालङ्काराः, अर्थालङ्काराश्च। शब्दालङ्काराः अनुप्रासादयः, अर्थालङ्काराः उपमादयः। कटककुण्डलादिवत् भवन्ति। कटकं, कुण्डलम् इत्यादीनि देहस्य, शरीरस्य शोभावर्धकानि आभूषणानि, तद्वत् भवन्ति अलङ्काराः। पुनः रीतयः। रीतयः नाम वैदर्भीप्रमुखाः रीतयः। विशिष्टा पदरचना रीतिः इति उक्तमस्ति। पदानां विशिष्टरचना एव रीतिः इत्युच्यते। ताः रीतयः भवन्ति वैदर्भी, गौडीया, पाञ्चाली इत्याद्याः रीतयः। अवयवसंस्थानविशेषवत्। अवयवाः ये भवन्ति अस्माकं देहे, हस्तः, पादः, नासिका, अक्षिणी इत्यादि अवयवसंस्थानवत्। यथा सर्वे अवयवाः तत्तत् स्थानेषु सुष्ठु अवस्थिताः, तर्हि शरीरं यथा सुन्दरं दृश्यते, तद्वारा आत्मा यथा सुन्दरः इति दृश्यते, तथैव अत्रापि रीतयः, वैदर्भीप्रमुखाः रीतयः अपि अवयवसंस्थानविशेषवत्, अङ्गसङ्घटनावत् देहद्वारेण नाम शरीरद्वारा, काव्यशरीरद्वारा नाम शब्दार्थद्वारा तस्यैव काव्यस्य आत्मभूतं रसम् उत्कर्षयन्तः, उत्कर्षं साधयन्ति काव्यस्य उत्कर्षकाः इति उच्यन्ते। अत एव यद्यपि गुणानां रसधर्मत्वं, यद्यपि गुणाः रसधर्माः एव, इदानीं गुणानां विषये एव वक्ष्यते। यद्यपि एकत्रैव गुणालङ्काररीतयः इत्युक्तं तेन,
गुणानां विषये एव वक्ष्यति, यतोहि रसेन सह साक्षात् सम्बद्धाः गुणाः। यद्यपि गुणानां रसधर्मत्वं, रसस्यैव धर्माः मम्मटाचार्येणापि उक्तं, ये रसस्याङ्गिनो धर्माः शौर्यादय इवात्मनः इति। तथापि गुणशब्दः अत्र गुणाभिव्यञ्जकशब्दार्थयोः उपचर्यते। उपचर्यते नाम गौणरूपेण तत्रापि अन्वयं प्राप्नोति। कुतः तथा उच्यते इत्युक्ते, इदानीं शौर्यादयः यद्यपि आत्मधर्माः, तथापि तेषाम् अभिव्यक्तिः कथं भवति? शरीरद्वारा एव भवति। इदानीं रामः शूरः इति वदेम, रामस्य शौर्यं कथम् अभिव्यज्यते? तस्य शरीरद्वारा, बाणप्रयोगे इत्यादि रीत्या। एवमेव काव्येऽपि रसस्य माधुर्यादयः गुणाः, रसस्य धर्माः माधुर्य ओजस् इत्यादयः गुणाः शब्दार्थद्वारा एव अभिव्यज्यन्ते। अत एव शब्दगुणाः अर्थगुणाः इत्येव गुणानामपि विभागः भवति। अत एव माधुर्यादयः गुणाः मुख्यतया रसधर्माः, गौणरूपेण शब्दार्थयोः धर्माः। तदेव एवम् उक्तं विश्वनाथेन, यद्यपि गुणानां रसधर्मत्वं तथापि गुणशब्दः अत्र गुणाभिव्यञ्जकशब्दार्थयोः उपचर्यते, उपचारेण अन्वेति। अतः गुणाभिव्यञ्जकाः शब्दाः रसस्य उत्कर्षकाः इत्युक्तं भवति इति प्रागेव उक्तं। गुणाभिव्यञ्जकाः शब्दाः रसस्य उत्कर्षकाः, तथैव गुणाभिव्यञ्जकाः अर्थाः अपि रसस्य उत्कर्षकाः भवन्ति। येषामपि विशेषोदाहरणानि वक्ष्यामः इति वदति। वक्ष्यामः इत्युक्ते शब्दगुणानाम् अर्थगुणानां च यत्र निरूपणं वर्तते तत्र विशेषरीत्या वयं वक्ष्यामः इति साहित्यदर्पणकारः वक्ष्यति। एतावता साहित्यदर्पणस्य प्रथमपरिच्छेदः समाप्तिमेति। अस्मिन् प्रथमपरिच्छेदे अस्माभिः किं किं दृष्टं, के विषयाः परिशीलिताः अस्माभिः इति संक्षेपेण अस्माभिः एकवारं द्रष्टव्यं भवति। प्रप्रथमतया मङ्गलश्लोकः विरचितः। शरदिन्दुसुन्दररुचिः चेतसि सा मे गिरां देवी अपहृत्य तमस्सन्ततमर्थानखिलान् प्रकाशयतु इति। तत्रैव विश्वनाथेन अखिलान् अर्थान् प्रकाशयतु इति काव्यशास्त्रस्य त्रयः अर्थाः ये अङ्गीकृताः, वाच्य लक्ष्य व्यङ्ग्यश्चेति, तेषां सूचना दत्ता। तदनन्तरं चतुर्वर्गफलप्राप्तिः सुखात् अल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते इति काव्यस्य प्रयोजनानि विश्वनाथेन निरूपितानि। तत्र शास्त्रकाव्ययोः भेदः तेन सप्रमाणं दर्शितः। सुखेन धर्मार्थकाममोक्षाणां लाभः काव्येन विना अन्येन न सम्भवति इत्येतत् तेन प्रतिपादितमस्ति। तदनन्तरं मम्मटाचार्योक्तकाव्यलक्षणं तेन खण्डितं। तत्र प्रत्येकमपि पदं तेन खण्डितमिति वक्तुं शक्यते अस्माभिः। अदोषवि इत्येष शब्दः अपि असाधु,
सगुणौ इत्यपि न वक्तव्यम्, अनलङ्कृति पुनः क्वापि इत्येतदपि असमीचीनं। सर्वरूपेणापि मम्मटाचार्योक्तं काव्यलक्षणं तेन खण्डितमस्ति। तथैव काव्यलक्षणविषये, काव्यस्वरूपविषये कुन्तकाचार्यस्य यद् मतमस्ति, वक्रोक्तिप्राधान्येन यदुक्तं तेन, पुनः आनन्दवर्धनाचार्येण यदुक्तम्, एतत् सर्वमपि तेन खण्डितम्। तथा अन्येषाम् आलङ्कारिकाणां काव्यस्वरूपं खण्डयित्वा स्वकीयं काव्यस्वरूपं प्रतिपादयति विश्वनाथः। वाक्यं रसात्मकं काव्यम् इति। यत्र काव्ये रसः भवति तत्रैव तस्य काव्यत्वं सम्भवति। रसाभावे काव्यत्वमपि न सङ्गच्छते इत्येतत् तेन सप्रमाणं प्रतिपादितम्। तदनु रसस्य अङ्गत्वेन यः भवति दोषः, तस्यापि स्वरूपं प्रतिपादितं, दोषाः तस्य अपकर्षकाः इति। तदग्रे ये गुणाः भवन्ति रसाभिव्यञ्जकाः, ते प्राधान्येन रसधर्माः, गौणरूपेण उपचारेण शब्दार्थयोः धर्माः अपि भवन्ति इत्येष विचारः तेन प्रतिपादितः। तदनन्तरम् अलङ्काराः कीदृशाः भवन्ति, कटककुण्डलादिवत् भवन्ति, रीतयः अवयवसंस्थानविशेषवत् भवन्ति इत्यादिरीत्या तेन अलङ्कारप्रस्थानं, रीतिप्रस्थानं, वक्रोक्तिप्रस्थानं, ध्वनिप्रस्थानम् इत्यादीनि प्रस्थानानि किञ्चिदिव विरुद्ध्य खण्डितानि। सर्वांशेन यद्यपि खण्डनं नास्ति, तथापि काव्यस्वरूपविषये तेषां मतानि साहित्यदर्पणकारेण न अङ्गीकृतानि। एवम् एतेषां प्रतिपादनं कृत्वा, एतेषां विषयाणां प्रतिपादनं कृत्वा प्रथमः परिच्छेदं समापयति विश्वनाथः। अस्य नाम भवति काव्यस्वरूपनिरूपणम् इति अस्य परिच्छेदस्य नाम। इतः परं वयं द्वितीयपरिच्छेदं प्रति गच्छामः अग्रिमे पाठे। धन्यवादः।